जनार्दन पापमेवाश्रये तस्मात् हत्वैतानाततायिनः तस्मात् नरः वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं विगतं हत्वा सुखिनः स्याम माधवः यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्विर्जनार्दन कुलक्षयेन नश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मो विभवत्युत अधर्माद्विभवात् कृष्णम् तद्दुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च परं विदितशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः। संजय उवाच कृपयाविष्टो वस्त्रपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यदुष्टमत्सर्जमकीर्तिकरमर्जुन दैर्यं नास्मममानैतत्त्वयुपपद्यते शुक्रं हृदयदौर्बल्यन्त्यतो दृष्टपरन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्गे द्रोणं च मधुसूदन विषुविप्रतियोत्स्यामि भूधारा मधुसूदन गुरून् हत्वा इमान् श्रेयो भोक्तुं वैकमपीह लोके हत्वा गुरून् हैव बुद्धीय भोगान् रुचिरप्रदितान् चैतद्विस्मः कतरन्नो गरीयो यद्वा जयेम यदि रामो जयेयुः या एव हत्वारनिजीविषामस्तेव स्थितारमुखे आर्तराष्ट्राः कार्पण्यदोषो महदस्वभाव पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयसानि चित्रं भूमि तन्मे शिष्यस्तेऽहं साधिमान् त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्याद्यक्षोपमुच्छोषणमिन्द्रियाणाम् अवाप्तभूमावसर्ववृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्सैति गोविन्दमुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रासन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्तं प्रज्ञावादां सभाषसे गतासु न गतासु जनानुशोचन्ति पण्डिताः न देवाहं जातुना सन्नपने मे जनाः न चैव न भविष्यामस्तरेव वयमतः परम् तेनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरता कीर्तिरसत्कर्ममुह्यति माता स्पर्शात् कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यस्तांस्थितिश्च भारत यं हीनमेकलगम्ये पुरुषं पुरुषः सः दुःखसुखं धीरं सोमृतत्वा
कल्पते नासको विगते विनाशमप्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्तरिमे देहानि नित्यशोका शरीरिणः अनाशिनो प्रमेयस्य तस्मात् युध्यस्व भारत ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता न भूयः अजो नित्यः शाश्वतः पुराणो नान्यते नान्येन शरीरे वेदाविनाशिनं नित्यं व्ययम् कथं च पुरुषः पादकं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्न विषशक्तानि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयन् मारुतः अच्छेद्यो यमदायोरमक्लेद्यो शोष एव च नित्यः सर्वगतस्थानो न चरोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमविकारोऽयमुच्यते तस्मादेवं विदित्वैनन्नाशोचितुमर्हसि अतः नित्यं वा मन्यसे कृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि तस्य जन्ममृतस्य च तस्मादपरिहार्यते न शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमव्यक्तानि भारत अव्यक्तविधनान्येव तत्र परिदेवना आश्चर्यवत् तस्य विकसितेन आश्चर्यवच्चैनं न शृणोति श्रुत्वाप्येन वेद न चैव कश्चित् देहि सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चारेष्य न विकम्पितुमर्हसि धर्म्यादियुद्धाश्रेयो क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वगतकालमपावृतं सुखिनक्षत्रियापादलवन्ते युद्धमीदृशम् अथ चेदुपमनन्तरं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि करिष्यन्ति ते व्ययम् सम्भावितस्य च कीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मोक्ष्यन्ते त्वामहारथाः येषां तत्त्वं महतो भूत्वा यास्यसि लाभम् अवाच्यवादां च बहुं भविष्यन्ति च वाहिकाः निन्द्यन्त तव सामर्थ्यं ततो दुःखतरं किम् अतो मा प्राप्स्यसि स्वर्गं जित्वा वा मोक्षसे मयि तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखेषु जयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा देवी सांख्ये बुद्धिर्योगे मां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि देहाभिकर्मणासोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायादिकः बुद्धिरेके अवृणन्दनम् वंशाकायनन्ताश्च बुद्धयो व्यवसायिनम् यानि मां पुष्टिदं वाचं प्रपद्यन्ते तपस्विनः वेदवादरतावादनानि नसीदिवादिनः कामात्मानसर्वधर्मधर्मप्रदाम् क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यगतस्थानां मया वर्ततेरताम् व्यवसायात्मिकः बुद्धिः समानौ न विधीयते त्रैगुण्यविषयाय त्रैगुण्योऽवादिनः निर्गुण
सिद्धसिद्धोषणो भूत्वा समत्वं योगमुच्यते दूरेण यं कर्म बुद्धियोगार्थमञ्जय बुद्धौ शरणमहमिच्छ कृपणा फलहेतवः बुद्धियुक्तो ददाति उदे सुकृतश्रुते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मणः बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता फलं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतिकरिष्यति तदा संकासि निर्भेदं श्रोतव्यस्य श्रुतस्य च श्रुतिः प्रतिपन्ना ते यदा दास्यति निष्करा समाधानवशरा बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य भाषा समाधिस्थस्य केशव स्थितभीतिं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजापतिर्कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना पुरुषस्थितप्रज्ञस्तो लोक्यते दुःखेषु समुद्रमनस्केषु विगतः सुखः वीतरागभयतो रसितनिर्मुनिरुच्यते यः सर्वं प्राणनिश्चयेन ततः प्राप्य सुखासुखम् नाभिनन्दयन्तेति तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मो वालीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विवर्तन्ते निराहारस्य देहिनः रसवर्धन्यसौख्यस्य फलं दृष्ट्वा निवर्तते न ततोऽपि कौन्तेय पुरुषस्य विवर्तितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्तासीतमत्परः वसेहि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता यतो विषयः पुंसः सङ्गस्तेषु परायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रमात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्येति देहात्मा साधमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो जातु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य युक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरकार्यमनोनुविधीयते तदस्य रहति प्रज्ञां वायुर्नावमिवाम्भसि तस्मात् यस्य महाभावो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागर्ति भूतानि सा निशा पश्यतो मुनेः प्रतिष्ठं समुद्रमापप्रविशन्ति यद्वत् तद्वत्त्वायं प्रविशन्ति सर्वे तथान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्रह्मनिष्ठितिपादानं प्राप्य विमुह्यति जित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते ॐ नमः सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धे जनार्दन तत्किं कर्मणि मां नियोजयसि केशव व्यामिश्रेणेन वाक्येन बुद्धिं मोहयसि भवेत् तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया
चैतन्यसमादेव सिद्धिं समधिगच्छति नैकिञ्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते अवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य मनसा स्मरन् इन्द्रियार्थविमूढास्तानित्याचारस उच्यते यस्मै मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगमसक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च तेन प्रसिद्ध्येत कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकयन् कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर च यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविष्यत्वं देशवोऽसिष्टकामधु देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् यो देवा दास्यन्ते यज्ञभाविताः प्रेरदान प्रदायैर्यो यो मुक्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वहं पापा एव सन्त्यात्मकारणा अन्नात् भवति भूतानि पर्जन्यादन्न सम्भवः वर्षात् भवति पर्जन्यो यज्ञकर्म समुद्भवः कर्मोद्गमो विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तयन् चक्रं नानुवर्तयति वयः अदारुरिन्द्रियाणामो भोगं पार्थसजीवति यस्मात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनाथो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः कर्मणेव हि संसिद्धिर्मार्तिका जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्र देवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पातासि कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदीयमन्न वर्तेयं जातु कर्मण्यतन्त्रितः महात्मानुवर्तन्ते मनुष्या पात सर्वशः उच्चीदेयुरिमे लोकानां कर्मचेदवम् शङ्करस्य च कर्ता श्यामुपहन्यामि मां प्रजाः सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वां सदा सक्तश्चिकीर्षुर्लोकसङ्ग्रमम् प्रबुद्धिवेदजनयेतज्ज्ञानं कर्मसङ्गिनां शोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतैः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववेदो महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते
प्रकृते गुणसम्पूर्णा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्नविचालये मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा निराशे विमोहो भूत्वा युधस्व विगतज्वरः ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढास्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्या प्रकृते ज्ञानवानपि प्रकृतिं ज्ञानि भूतानि निग्रहः किं करिष्यति इन्द्रियार्थेन्द्रियास्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् योग्यस्य परिपन्थिनौ श्रेयान् स्वधर्मविगुणान् परधर्मान् स्वधर्मेण न श्रेयः परधर्मोपयामः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापञ्चरति पूरुषः अन्विषन्नपि वाष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापापा विद्येन वैरिणम् धूमेनाम्रियते वह्ने यथादर्शो मलेन च यतोऽल्पेनामृतो धर्मस्तथा तेनेदमामृतम् आमृतेन ज्ञानमेतेन ज्ञानिनो नित्यवैरिणाम् कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोचयत्येष ज्ञानमावृत्य तेऽनिदम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजह्येन ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जय शत्रुमहाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। श्रीपरमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच इमो विपश्यते योगं प्रोक्तवानहमव्ययम् एवं परम्परा प्राप्त इमं राजर्षयो सकाले श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चारुणम् तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिः स्वामधिष्ठाय सम्भवाम्यायमानया
यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे नित्यं जीवयो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधान्मयानामुपाश्रिताः बहवो ज्ञानतपसा कृतानां सिद्धिं यजन्त्वयदेवताः क्षिप्रमानुषं लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः गुरुकर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मुक्ष्यसे शुभात् कर्मणि यदि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्मयः पश्येत् अकर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स्वयुक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणः समाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मणो दुरितवृतोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्त्य सर्वपरिग्रहः शारीरं केवलं कर्म दुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ कृत्वापि न निबध्यते गतशङ्कस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महवे ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना एवमेवापरे यज्ञै योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञै यज्ञेनैवोपजुह्यते श्रोत्रादीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादिन्विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा योगयज्ञा तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रताः कपाले जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारा प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्मसनातनम् नायं लोकोऽस्त्र यज्ञस्य पुरोऽन्यः पुरुषोत्तमः एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान्निद्धिनां सर्वान् एवं ज्ञात्वा विमोक्ष्यते श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञानी परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानेन तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव
येन भूतान्यशेषेण दक्षस्यात्मन्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव रुधिना सन्तरिष्यसि यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तस्मात् योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयमेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति पद्यश्च श्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणि ज्ञानसंकीर्ण संशयः आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्बुद्धं हृष्टं ज्ञानासिद्धमनः चित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचमोऽध्यायः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनरोगं च संसते यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगस्य निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ध्येयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथग्बाधाः प्रवदन्ति न खण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। यत्साङ्ख्यैर्प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मणचिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विस्मृतन् क्रोधन् निर्विशन्नुविशन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न तापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसे। कुर्ते हि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नारत्ते कस्यचित् पापं न चैव सुकृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तदज्ञानै येषामावृतमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्त्वम्। तद्बुद्धयः आत्मानस्तन्मिथ्यास्तत्परायणाः
गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्दोषकल्मषाः विद्या विनय सम्पन्ने ब्रह्मणि गतिहस्तिनि सुनिचैव स्वभावे च पंडिता समदर्शिनः सर्वो येषां साम्ये स्थितं मनः निर्दोषं निशमं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रमुच्येत् प्रियं प्राप्य न विद्येत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः कायस्पर्शेन सुषुप्तात्मा विन्दत्यात्मनि यस्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शदा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यस्सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं सयुक्तस्य सुखी नरः योऽन्तशुकोऽन्तरारामस्तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः कल्मषाः चिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पष्टां कृत्वा बहिर्बाह्यं चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्ष्य परायणः निगतेच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यस्य तपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु पंचमोऽध्यायः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः। श्री भगवानुवाच अनाशकर्मफलाय कर्मकरोति यः तस्य च योगी च न चाप्रियः यः संन्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न यः संन्यस्तसंतो योगी भवति कश्चन आरुषोन्मे योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमकारणमुच्यते यदा हितेन्द्रियादेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढः उच्यते उत्तरेणात्मनात्मानमवसादये आत्मैव यामनो बन्धुरात्मैव पुरात्मनः बन्धुरात्मात्मनस्य ये नात्मैवात्मनाजितः अनात्मनस्तु सद्वृत्वेव देहात्मैव शत्रुवस्त्यात्मनास्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानदृष्टात्मा कूटस्थो विदितेन्द्रियः युक्तैत्युच्यते योगी समलोष्टास्मकाञ्चनः सुहृन्मित्रायुदासीन मध्यस्थद्वेषवन्तुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं राशिस्थितः एकाकीयतचित्तात्मा निराश्रितपरिग्रहः शुचौ देशे प्रतीताभ्यस्थिरमासनमात्मनः नाभ्युत्थितं नाभिनीचं चैलाजिन कुशोत्तरम् तत्रैकाग्रं मनः यतचित्तेन्द्रियस्य उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये सममायशो जीवन्धारयन्न
चलं स्थिरां सम्प्रेक्ष्य नासिकां स्वोद्दिशश्चानवलोकयन् प्रशान्तात्मा ब्रह्मचारि प्रदेशितां मनसंयम्य चित्तो युक्तासीतमत्परः युक्तं सदा मानं योगी नियतमानसः शान्तिर्निर्वाण परमामत्संस्थामधिगच्छति नाद्यश्नतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तमात्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यदा दीपो निवातस्थो लिप्यते सोपमः स्मृता योगिनो यदचित्तस्य युज्यतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र दैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमार्गं तिलयन्तर्बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न दैवायं स्थितश्चलति तत्त्वतः यल्लब्धाचापरलाभं मन्यते नाधिगच्छतः यस्मिन् स्थितो न दुःखेन गुरुणापि विचार्यते तं विद्यात् दुःखसंयोगवियोगयोगसञ्चितं स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा सङ्कल्पप्रवाहमां त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्यं विधियं समनुततः शनैः शनैः परमेव बुद्ध्या आत्मसंस्थापनं कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरसि मनश्चञ्चलमस्थिरं ततस्ततोऽन्यन्यैतदात्मन्येव वशन्तयेत् प्रशान्तं संयेन योगिनं सुखमुत्तमम् उपैति शान्तरजसंग्रामभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्कृतम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मानं यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थयो मायैकत्वमाश्रितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्य साम्येन मधुसूदन एतस्यां न पश्यामि चञ्चलत्वास्थितिं चञ्चलमिव न कृष्णं प्रमाति बलवदृढं तस्याहं निग्रहं मन्ये वायोरिवसुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहश्चलम् अभ्यासेन तु कौन्तेय वैराग्येण प्रयुज्यते असंयतात्मना योगो दुष्टां वैति मे मतिः पश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयतिश्रद्धयो वेदो योगाभ्यसमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो वैर्विभ्रष्टस्थितिनामिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपति एतन्मे संशयं कृष्ण चेत्तुमनस्य शेषतः त्वदन्यः संशयस्यास्य चेत्ता नोपपद्यते श्रीभगवानुवाच पादनैवेहनामुद्रविनाशस्य विद्यते नैकल्याणदुःखस्य गच्छति प्राप्यपुण्यकृता लोकानुशित्वा शाश्वती समाः शुचीनां श्रीमदादेः योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतदपि दुर्लभतरलोके जन्म यदीदृशं तत्कथं बुद्धिसंयोगं लभते पौर्वदेहिकं यततो भूय संसिद्धौ गुरुनन्दन पूर्वाभ्यासेन तेनैव क्रियते अवशोऽपि सा जिज्ञासुरभियोगस्य शब्दब्रह्मादि वर्तते प्रयत्नाचरमानस्तो योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धस्ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्यो विमतोऽधिकः कर्मिभ्यधिको योगी यत्नयोगी भवार्जुन
योगिनामपि सर्वेषां तदेनान्तरात्मना सत्तावान् भजते यो मां समे युक्ततमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे परमात्मने नमः। श्रीमद्भगवद्गीता अधशतमोऽध्यायः। श्रीभगवानुवाच मय्यर्पणमादायैवैर्विद्यमदाश्रयः असंशयं समब्रह्मा यदाध्यास्य सर्वं ज्ञानन्तेऽहं सविज्ञानमिदं वक्ष्यामि शेषतः। यज्ञात्वानेन भूयो यज्ञातव्यमवशिष्यते मनुष्याणां सर्वेषु कश्चित् यतविशिष्टये यततामविशिष्टानां कश्चित् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कारं मे विद्या प्रकृतिरस्तदा अवरेयमिदत्वन्यां प्रकृतिं विद्धि मे परा। जीवभूतां महाबाहो ययेतत्कार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृष्णस्य जगतः प्रलयस्तदा मत्तः परतरुणान्यद्विद्येदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रवास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दके पौरुषं नृषु पुण्यो गन्धपृथिव्यां च तेजस्यासि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजमां सर्वभूतानां विद्युत्पार्थसनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनाम् बलं बलवदाञ्जानं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसंस्थां मत्त एवेति संविद्धि तत्त्वं तेषु ते वै। त्रिविर्गुणमयैवावैवेति सर्वमिदं जगत् कोऽयि तन्नापि जानाति मामेव परमव्ययम्। त्रैविर्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मान्तस्तुतिनो मूढा प्रपद्यन्ते नराधमाः मायया बहुसंज्ञानाः महापमाश्रिताः। चतुर्विधा वदन्ते मानि जनान् सुकृतिनोऽर्जुन आतो विद्यानि च भरतर्षभ। तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽप्यस्तं मां सत्यमहमप्या। उदारा सर्व एवैते ज्ञानि स्वात्मैव मे मतम्। आस्थितः स युक्तात्मा मामेवानुत्तमां गतिम्। बहुनायकनामस्ते ज्ञानवान् प्रपद्यते वासुदेवः सर्वमिति सर्वात्मासु दुर्लभः। कामैस्तैस्तैर्हृतज्ञाना प्रपद्यन्ते न्यदेवताः तं तन्यमवासाय प्रकृत्या यदाश्रया। यो योऽन्यमन्तः सत्तयाति सुविशति तस्य तस्याचलां सत्तां तामेव विददाम्यहम्। सदया रसया युक्तः तस्याराधनमीहते लभते जगतकामात्मयैव बीजानितान्। मन्तवन्तु वदन्ते शान्तत्वत्यल्पमेधसा देवान्देवयो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यते मामबुद्धयः परं भावमजानन्तो महायमनुत्तमम्। नाहं प्रकाशं सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसम्बन्धेन द्वन्द्वो मोहेन भारत सर्वभूतानि सम्मोहं सर्वे यान्ति परन्तप। येषां द्वन्द्वसम्भावैजनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता वदन्ते मां तदव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्मचर्ययुक्तमध्यात्मं कर्मचाकिलं। साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम षष्ठोऽध्यायः।
किं प्रोक्तमधिदैवं किमुच्यते अधियज्ञस्य सर्वोऽत्र तेजस्मिन् मधुसूदन प्रयाणकाले च कथञ्जयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भव करोति सर्गः कर्म संहितः हरिभूतं शिरोभावः पुरुषश्चाधिदैवतम् हरियज्ञोऽहमेवादादेहे देहमुदाम्बरा अन्तकाले समावेव स्मरस्वातलेवरम् यप्रयाति समस्थापय्याति नास्त्यत्र संशयः यज्ञं वा मिश्रणं भावं च दृश्यन्ते कलेवरम् तमेवैति कौन्तेय सदा सद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिर्मामे वैश्यस्य संशयम् अभ्यासयोग उत्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणामनुशासितारमणोरणीनां समनुस्मरेद्यः सर्वस्य भावारमचिन्त्यरूपमादित्यवर्णं तमसः परिस्था प्रयाणकाले मनसा चलेन सत्यायुक्तो योगबलेन चैव परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विसन्ति यज्ञादयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवच्ये सर्वकाराणि संयम्य मनोभिरुध्य च मूर्ध्याधारमनःप्रावाचितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याकरन् मामनुस्मरन् संशयादिवरमाङ्गतिम् अलम्यतेरा सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थनित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाभवन्ति महात्मानः संसिद्धिं परमां गताः अब्रह्मभुवनाल्लोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तमहरिर्ब्रह्मणो विदुः रात्रियुगसहस्रान्ते होरात्रविदो जनाः अद्यत्तार्यन्ते सर्वाः भवन्त्यहरागमे प्रात्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतप्रासैवायं भूत्वा भूत्वा प्रलीयते प्रात्यागमेव शपार्थ प्रथमत्यहरागमे परतस्मात्तु भावोऽन्यो व्यक्तो व्यक्तः सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाह परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परमार्थसत्यालभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले पुनरावृत्तिमावृत्तिं चैव योगिनः प्रयातान्ति तं कालं पश्यामि भरतर्षभ अग्निज्योतिरः शुक्लश्रवणमासः उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमोरग्निस्तथा कृष्णश्रवणासः दक्षिणायनम् तत्र चान्द्रमसि ज्योतिर्योगे प्राप्य निवर्तते शुक्लपुरुषेण क्रियते जगतः शाश्वते मते एकया यज्ञनामन्यया वर्तते पुनः नैते श्रुति पार्थजानं योगे मिहति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन विद्येषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अन्येषु तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। श्रीभगवानुवाच इदं तु ते मुयतमं प्रवक्ष्याम्यनसूयते ज्ञानविज्ञानचैतन्यज्ञात्वा मोक्ष्यसे शुभात् राजविद्याराजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षापदं धर्मं सुखं सत्यमव्ययम् अश्रद्धधानां पुरुषा धर्मस्य स्मरन्तः अप्राप्यमान् निवर्तन्ते मृत्युसंसारवत्सम्
मया ततमिदं सर्वं जगद्व्यक्तमूर्तिना मत्स्थानि सर्वभूतानि प्रजाहन्ते स्ववस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभुवना च भूतस्थो ममात्मा भूतभावना यथाकाशस्थितो नित्यं वायुः सर्वत्र भूतवान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिर्यान्ति मामिकाम् कल्पक्ये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं त्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिदं कृत्स्नम् अवसं प्रकृतेर्वशात् यतमान्तानि कर्माणि निवर्तन्ते धनञ्जय उदासीनवदासीनमसक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिसूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवदानन्ति मामूढा मानसे कर्माश्रितम् परं भावमजानन्तो मम भूतमैश्वरम् राजसीमाश्रितैव प्रकृतिं मोहिनीं स्थिता महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजत्यगैनमनसो ध्यात्वा भूतानि तव्यम् सततं कीर्तयन्तो मां यतस्ततुरव्रताः नमस्यन्तश्च मां भद्रा नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्येयततो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोऽहम् यज्ञस्वरामहमौषधम् अन्तोऽहममेवाजमहमविरहम् पितामहस्य जगतो माता धाता पितामहः वेदं पवित्रमो भारवृक्षामयतिरेव च गतेर्भरतामवृषाधिनिवासः शरणं कुरु प्रभवप्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमवर्षं निर्गुणामृत्युदानं अमृतं चैव मृतश्च सततस्ताहरुजिरम् त्रैविद्यामां सोमपापूतपापा यज्ञैर्विश्वास्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते संवृत्वा स्वर्गलोकं विशालम् हीने पुण्ये मर्त्यलोकं विशन्ति एवं धर्ममनुप्रपन्ना लभन्ते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्यानियुक्तानां योगक्षेमवयाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामनुजानन्ति तत्त्वेनातस्य बन्धिते यान्ति देववृथा देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेभ्यः यान्ति मर्त्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं वक्तुवरुणं नामि प्रयतातु मनः यत्करोषि यदस्मासि यद्जुहोषि सदासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि
ये वदन्ति त्वां भक्त्यामयिते येषु चाप्यहम् अपि चेत् दुराचारो भजते मामनन्यवान् साधुरेव समन्तव्य सम्यक् व्यवसितो हितः यज्ञं निवारति धर्मात्मा स्वच्छान्तिर्निगच्छति कौन्तेय प्रतिजानीहि न मे प्रणश्यति मां विपातव्यवाश्रित्य ये पितुपापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्ते धियाधिपरागति किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यमनुपं लोकं इमं प्राप्य वदस्व माम् मन्मना भव मद्भक्तो मर्यादे नमस्कुरु मामे वैश्यसि युक्त्वैवमात्मानं मद्वरायण ॐ तत्सदिति परमात्मने नमः। श्रीमद्भगवद्गीता अथ दशमोऽध्यायः। श्रीभगवानुवाच भूयेव महाबाहो यत्तेऽहं प्रीयमाणाय भक्त्याभिषिक्तकाम्यया न मे विदस्सुरगणा प्रणवन्नमहर्षयः परमादेवानां महर्षीणां च सर्वशः यो मामजमनादिं चैवेत्ति लोकमहेश्वरम् असम्मूढसमर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता दृष्टिस्तपोदानं यशो यशः भवन्ति भावा भूतानां मत्स्यैव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमाः प्रजाः एकां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तत्सर्वं न वर्तते इति मत्वा वदन्ते मां बुधा भावसमन्विताः मच्चित्ता मच्चित्तप्राणबोधयन्तः परस्परं स्वयं नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तन्येन मामुपयान्ति ते तेषामेवानुकम्पार्थमहमज्ञानजन्तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं वेद्यमादिदेवमजं विभुम् आहुस्त्वामृषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलोक्यासस्वयं चैव प्रवेशिमे सर्वमेतं मन्ये वदसि केशव नैते भगवन्त्यस्यो विदुर्देवानदानवाः स्वयमेवात्मनात्मानैव पुरुषोत्तमः भूतभावनभूतेश देवदेव जगत्परे प्रथमर्हस्य देशेन दिव्यात्मविभूतयः यातेर्विभूतिर्योगानि मां त्वं व्याप्यतिष्ठसि कथं विद्यामहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु स्थितोऽसि भगवन्मया विस्मरेणात्मनो योगं विभूतिं च जनार्दन भूयं कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्याध्यात्मविभूतयः राजानि तत्त्वश्रेष्ठ नास्त्यन्तो विस्तरस्यामि अहमागान्धारे सर्वभूताशयस्थितः अहमादित्यमत्यञ्च
आदित्यानामहं विष्णुर्ज्योतिषामृतिरं सुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि विद्वेषो यक्षरक्षसाम् पशूनां पारतश्चास्मि मेरुशिखरिणामहम् पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम् सेनानीनामहं स्कन्दस्थलसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थसर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथसिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्यमाममृतोद्भवम् ऐरावतं नरेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् रजनीष्टास्मि तं सर्पः सर्वाणामस्मि वासुकी अनन्ततास्मि नागानां वरुणो यादसामहम् पितॄणामयनाथास्मि यमस्संयमदामहम् ब्रह्मादशास्मि दैत्यानां कालकलयदामहम् मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च मच्छिणाम् पवनपवतामस्मि रामशस्त्रकृतामहम् यशाणां मकरश्चास्मि सूतसामस्मि जाह्नवी सर्गाणामादिरत्वस्यामर्थं चैवाहमर्जुन अध्यात्मविद्याविद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वसामासितस्य च अहमेव ब्रह्मोधातां विश्वतोमुखः मृत्युः सर्वहरश्चाहमुद्भवत्यभविष्यताम् कीर्तिर्वाचनारीणां स्मृतिर्मेधावृतिश्च माम् बृहत्सामतदासानां गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहम् त्रयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् वृष्णीनां वासुदेवस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुसना कविः छन्दोदमयतामस्मि नीतिरस्मि निगेषताम् मन्नं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यच्चान्मया भूतं चराचरम् नातोऽस्मि मम दीर्घानां विभूतीनां परन्तप एष पुत्रेश तत्रोक्तो विभूतेर्विस्तरो मया यद्यन्मत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावसत्सर्वं मम तेजं ससम्भवम् अथवा बहुनैतेन किञ्चातेन तवार्जुन विविधग्रामिणं तत्सङ्गेकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां श्रीमद्भगवद्गीता अध्यायः मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच अस्य मे वादरूपाणि शतशोकसहस्रशः नानार्याणि दिव्यानि नानावर्णाकृतीनि च पश्यानित्यानतोऽनुराधर्षणमवततः बहून्यकृतपूर्वाणि पदाचर्याणि भारत यैकत्रयः पश्यात् सचराचरम् मम देहे यथा
कर्तुमिच्छसि मां शक्यसे रक्षो मनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् अगन्त्य उवाच एवमुवाचो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेन लोकनयनमनेकाद्भुतदर्शनम् अनेन कल्याणविद्यायेकोन्नतायनम् दिव्यमानमलकरदिव्यदर्शनादेवनम् सर्वाश्चर्यमयेदेवाहं व्यवदोमुखम् विशूयसहस्रभवेद्युगमदुःखिता यदि वा सदृशी साक्षाद्भासस्तस्य महात्मनः तत्रैकत्रैः जगत्कृष्णं प्रविभक्तमनेकदा अवश्यदेव देवस्य शरीरे पाण्डवत्सला तत्सदृश्याभ्यो वृक्षरोमानन्त्यय प्रणम्यशतायं प्राञ्जलभारत अर्जुन उवाच पश्यामि देवां तव देवदेहे सर्वां तथा भूतविशेषसङ्घान् ब्रह्माण्डमेशं कमलासनस्थ ऋषिं च सर्वान् दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्नमद्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गगनचक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं सहन्तादयितारकर्तृतिवक्त्रमेयम् स्वभाक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानम् त्वमव्ययशाश्वतधर्मोऽगा सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यमनन्तबाहुं शशिशूर्यनेत्रं पश्यामि त्वां दीनवदासवक्त्रं स्वतेजसा विश्वमिदन्तवन्तं या वा पृथिव्योरिदमन्तरं निर्यातं त्वया